वासितां गन्धविश्रुतां मुनिनिषेवितां सादरेण वै ध्रुवपराशराभीष्टदप्रभो जनपगृह्यतां पाद्यमुत्तमां कनकशम्भुरे साविदं वरं जलसुवर्णमो ताफले युतां करसरोरुहा व्यामृतं मया जनपगृह्यताम् अर्घ्यमुत्तमां तवरमायुज सेवना जना नृपतिशन्दिभा सम्भवन्ति सुरतरङ्गिनी शुद्धवारिभिः जनपगृह्यताम् अर्पितं जलं देवगृह्यताम् आचमनं शुभं हरिपदाम्बुजा नर्मदामही शरयुजन्द्रभागाभयाहुता जलजवासितां स्नानहेतवे जनपगृह्यताम् अर्पितं जलं देवगृह्यताम् अर्पितं जलं पयस्नानं सुरगवोद्भवं वीर्यवर्धनं निखिलदेहिनां जीवनप्रदं शशधरप्रभां हेन संयुतं जनपगृह्यताम् अर्पितं पया शुचिपया समोद्भूतमृदुबला व्रजनिवासिभिः स्वादिदं शुभं रजतसन्निभां शीतलामयां जनपगृह्यताम् अर्पितं दधि उतमः प्रियां क्षीरजोद्भवां सकलदेहिनां सद्भवरदकां गोमुदसदृशां विष्णुदैवतां जनपगृह्यताम् अर्पितं कृतां हे मधुरदोद्भवां स्वादुमञ्जुलां मधुपमाक्षिका दैवी निर्मिता मधुरतामया गन्धसम्रदा जनपगृह्यताम् अर्पितं मधु हे मदनकारमुखाया विनिर्मिता मधुरदानविदा सर्वपापहा सरसदां गदा दारिकोपमा जनपगृह्यतां शुद्धशर्करा देवगृह्यतां शुद्धशर्करा ॐ हरिपदाम्बुजा नर्मदामही शरयुचन्द्रभागाभयाहुता हे जलजवासितां स्नानहेतवे जनपगृह्यताम् अर्पितं जलं देवगृह्यताम् अर्पितं जलं नमामि देवे तव पादपङ्कजा सुरासुरैव दिददिव्यरूपा भुक्तिं च मुक्तिं च ददासि नित्या भावानुसारे न सदा नराणाम् ॐ नमस्ते जन्यजले देवी नमः सागरगामिने नमस्ते पापनिर्मोचे नमो देवी वरानने त्वं राजा सर्वतीर्थानां त्वमेव जगदपिता याजितं देहि मे तीर्थं सर्वपापो प्रमोच्यते नर्मदा माता की जय।